पूर्वपक्षः कृतः सिद्धान्ते अत्र प्रत्यगात्मनः एव विषयत्वं नाम शुद्धस्यैव वेदान्तवेद्यस्य विषयत्वम् अङ्गीक्रियते यः विशिष्टः प्रत्यक्षसिद्धश्च स च न विषयः एवञ्च वेदान्तवेद्यः यः शुद्धः स एव विषयः प्रत्यक्षविषयीभूतस्य च विशिष्टस्य विषयत्वं मिथ्यात्वं स्वीकृत्य शास्त्राणां भासमानांशस्य सत्यत्वं वा मिथ्यात्वं वा यत्किमपि इदानीं विषयत्वं यदि शुद्धो न भाति इति वाक्यस्य विशिष्टतया कर्तृत्वाद्यभावविशिष्टतया अहं प्रत्ययवेद्यत्वं नास्ति तस्मात् तस्य विषयत्वम् इत्युक्ते तर्हि विशिष्टस्य विषयत्वमायाति शुद्धस्य विषयत्वमायाति वाक्ये सामान्यः मम बुद्धौ आगतः यथा शुद्धशब्दार्थ एव एभिः एवं निरुक्तः इति कृत्वा शुद्धत्वभञ्जकः अयं न भवति इति मम आशयः विवृणोमि शुद्धः इत्यस्य कोऽर्थः इत्येव अत्र विकल्पः कृतः तदानीं शरीरादिभ्यः भेदभायः तद्विशिष्टो वा शुद्धशब्दस्यैव अयं विकल्पः वर्तते तर्हि अद्वितीयाभावविशिष्टो वा इत्यादिरूपेण यदा विकल्पः क्रियते तदा सर्वत्रापि किञ्चित् विशेषणवैशिष्ट्यं तत्र आयाति एवञ्च द्वितीयसामान्याभावविशिष्टः इति यदा उच्यते तदा इदं विशिष्टत्वं शुद्धत्व अविघातकम् इति मत्वा नाम अभावरूपधर्मवैशिष्ट्यम् इदमस्ति इति मया चिन्तितं नाम अनुवादावसरे अन्यथा तत्रापि विशिष्टमेव तद्रहं शुद्धम् इति प्रश्नः उदेति अतः अभावरूपधर्मवैशिष्ट्यं स्वीकृत्य तदेव शुद्धपदार्थः भावरूपधर्मवैशिष्ट्यं नास्ति इति मत्वा भवद्भिः तथा अनुवादः कृतः इति मया तत् स्वीकृतमस्ति तदनुसारेण पश्यामश्चेत् इदानीं शरीरादिभेदविशिष्टः प्रतिपाद्यः इति उच्यमानेति तस्य शुद्धत्वभङ्गः नास्ति शुद्धत्वभङ्गस्तु नास्ति एव भासमान अंशस्य तात्त्विकत्वम् असदेव यदि असत् असत्त्वेन प्रतीयते तर्हि प्रवृत्तिर्न स्यात् असद्रयतं सत्त्वेन प्रतीयते एवञ्च येन रूपेण भ्रान्तौ यत् प्रतीतं सत्त्वेन रजत तादात्म्यं शुद्धौ प्रतीयते तेन रूपेण तादात्म्यं निषिध्यते सत्त्वविशिष्टरजतप्रतियोगिततादात्म्यं निषिध्यते एवञ्च न इदं रजतम् इत्यस्य पारमार्थिकं रजतं न इत्येवार्थः अन्यस्य निषेधे व्यावहारिकस्य वा प्रातिभासिकस्य वा असतो वा रजततादात्म्यस्य निषेधे तर्हि प्रवृत्तिः प्रतिबद्धा न स्यात् एवञ्च सत्त्वेन प्रतीतं रजततादात्म्यं सत्त्वेन रजततादात्म्यं निषिध्यते सत्त्वेन रजतम् इत्यत्र विषये तादात्म्ये नैव सत्त्वविशिष्टं यत् रजतं तत् तादात्म्यं निषिध्यते इदं रजतम् इति ज्ञाने रजततादात्म्यं शुक्तौ प्रतीयते तत्र च प्रतीयमानं रजत् रजतं स्वसिद्धान्ते सर्वथा असत् असदेव रजतं प्रत्यभात् इति भ्रम बाधा अनुभवानुरोधेन सर्वथा असति इति उच्यते एवञ्च भ्रमकाले प्रतीयमानं रजतं यदि असत्त्वेन प्रतीयेत तर्हि प्रवृत्तिर्न स्यात् अतः असद्रजतं सत्त्वेन प्रतीयते तत् तादात्म्यञ्च पुरोवृत्तिः प्रतीयते इत्यै कर्तव्यम् एवञ्च प्रतीतौ किं कारणं न असद्रजतप्रतीतिः असतः सत्त्वेन प्रतीतिः प्रवृत्तौ कारणं तर्हि प्रवृत्तिः कदा प्रतिगच्छति सत्त्वेन रजततादात्म्यनिषेधे प्रवृत्तिः प्रतिबद्धः एवञ्च
नेदं रजतम् इत्यत्र सत्त्वविशिष्टरजतप्रतियोगितभेदयेव तत्र विद्यते सत्त्वविशिष्टरजतसादात्यं निषिध्यते इत्येव अस्माकं मतं न तु प्रतीयमान असत्रजतसादात्यम् छात्रिणाम् अभिप्रायः एवमासीत् मिथ्यापदार्थविशिष्टस्य मिथ्यात्वे कर्तृत्वाभावादि कर्तृत्वाभावत्वशरीरभेदविशिष्ट शरीरभेदः मिथ्या भेदत्वविशिष्टः भेदः मिथ्या तादृशभेदविशिष्टः शुद्धोऽपि मिथ्या भवति इति शङ्का क्रियते तर्हि रजतविशिष्टः तत्र भेदः प्रतियोगितानुरूपसम्बन्धेन रजतविशिष्टः भेदः सः मिथ्यापदार्थविशिष्टः इति कृत्वा सोपि मिथ्या आगतः एवञ्च रजतभेदावगाहि ज्ञानस्यापि भ्रान्तित्वम् आपद्येत इत्येवमुक्तं तत्र हरिदासभट्टैः उक्तम् अस्माभिः मिथ्यावैशिष्ट्यं नोच्यते किन्तु सत्यवैशिष्ट्यमेव उच्यते पारमार्थिकरजतवैशिष्ट्यमेव तत्र भेदे भेदे उच्यते अतः तत्र एवम् आपत्तिः कर्तुं न शक्यते मिथ्याविशिष्टत्वे मिथ्यात्वप्रसक्तिः सत्यविशिष्टत्वमेव अस्माभिरुच्यते अतः मिथ्यात्वप्रसक्तिर्नास्ति परन्तु अयं भौमपादयोः वैधकरण्यापत्तिः भ्रमे यः भाति स एव भाति बाधकालेपि इत्येव वक्तव्यम् इति तु अंशः अवशिष्यते भवद्भिः पारमार्थिकत्वेन यत् रजतं गृहीतं तद्वैशिष्ट्यं भासते इत्युक्तिमात्रेण पारमार्थिकवैशिष्ट्यं न तत्र आयाति पारमार्थिकत्वेन भासं यत् तद् अपारमार्थिकमेव असदेव तद्वैशिष्ट्यमेव तत्र आगतमस्ति अतः अहं तु एवं वक्तुम् इच्छामि तत्र मिथ्यावैशिष्ट्यं नाम मिथ्यासम्बन्धः न हि सर्वेणापि सम्बन्धेन मिथ्याविशिष्टः मिथ्या भवति किन्तु केनचित् तादात्म्यसम्बन्धेन मिथ्याविशिष्टः सर्वथा मिथ्या भवति किन्तु प्रतियोगितानिरूपकत्वादिसम्बन्धेन मिथ्याविशिष्टः न हि मिथ्या भवितुम् अर्हति किन्तु सत्यत्वस्यैव तत् साधकं भवति अतः सम्बन्धे कश्चन अस्ति विशेषः अत्र च प्रतियोगितानिरूपकत्वसम्बन्धेन रजतवैशिष्ट्यं भाति तस्मात् सः भेदः मिथ्याविशिष्टः भेदोऽपि सत्य एव सत्यः एवञ्च अयं दृष्टान्तः सर्वथा नाङ्गीकर्तुं शक्यते मिथ्यारजतभेदः तत्र अभिप्रायस्तु सत्यत्वे यः भागः तद्भेदः भाति नेदं रजतमिति एवञ्च परिवसानं तु तत्र भवति इदं सत्यं रजतं नास्ति इत्यर्थः इदं भासमानं वस्तु न सत्यं रजतम् इत्यत्र पर्यवसानं भवति सत्यत्वेन यत् रजतं भाति एवम् असदेव आचार्याः नेदं रजतमित्यत्र पारमार्थिकत्वविशिष्टरजतप्रतियोगितभेदः उच्यते एव पारमार्थिकत्वप्रकारक
ಜ್ಞಾನ ವಿಷಯೀಭೂತ ರಜತ ಭೇದ ಉಚ್ಯತೆ. ಜ್ಞಾನ ವಿಷಯೀಭೂತ ಅರ್ಥಾತ್ ಪಾರಮಾರ್ಥಿಕತ್ವದಾಗಿ ಪಾರಮಾರ್ಥಿಕತ್ವ ಪ್ರಕಾರಕ ಜ್ಞಾನ ವಿಷಯೀಭೂತ ರಜತ ಭೇದ ಉಚ್ಯತೆ. ಪ್ರವೃತ್ತಿ ಪ್ರತಿಬದ್ಧ ಕದಾ ಭವತಿ ಪಾರಮಾರ್ಥಿಕತ್ವ ವಿಶಿಷ್ಟ ರಜತ ಭೇದ ವಿಧಾನೇ ಏವ. ಪಾರಮಾರ್ಥಿಕತ್ವೇನ ಜ್ಞಾತಂ ಯತ್ರಜತಂ ತದಿದಂ ನ ಇತ್ಯುಕ್ತೌ. ಪಾರಮಾರ್ಥಿಕತ್ವೇನ ಜ್ಞಾತಂ ಭ್ರಾಂತಿದಶಾಯಾಂ ಅಸದ್ರಜತಂ ತದಿದಂ ನ ಇತ್ಯುಕ್ತೌ ಪ್ರವೃತ್ತಿ ಪ್ರತಿಬದ್ಧ ನ ಭವತಿ. ಅತಃ ಪಾರಮಾರ್ಥಿಕತ್ವ ವಿಶಿಷ್ಟಂ ಯತ್ರಜತಂ ತದಿದಂ ನ ಇತ್ಯುಕ್ತೌ ಏವ ಪ್ರವೃತ್ತಿ ಪ್ರತಿಬದ್ಧ. ಏವಂಚ ತತ್ರ ಭೇದಸ್ಯ ಪ್ರತಿಯೋಗಿ ಪಾರಮಾರ್ಥಿಕ ರಜತಮೇವ. ಪೂರ್ವಂ ಪೂರ್ವಂ ಅತ್ರ ಪೂರ್ವವೃತ್ತೀನಿ ಆಸಮಾನಂ ರಜತಂ ಪಾರಮಾರ್ಥಿಕತ್ವೇನ ಮಯಾ ಪ್ರತಿಪನ್ನಂ. ಪರಂತು ಇದಾನಿಂ ಯತ್ ಪಾರಮಾರ್ಥಿಕತ್ವೇನ ಪ್ರತಿಪನ್ನಂ ತತ್ರ ವಸ್ತುತಃ ಪಾರಮಾರ್ಥಿಕತ್ವೇನ ಆಡ್ಯ. ಪರಂತು ನಿಷಿದ್ಧಮಾನಂ ತು ರಜತಂ ವಸ್ತುತಃ ಅಸದೇವ ಭವತಿ ಇತಿ. ಬಾಧಬುದ್ಧೌ ಪಾರಮಾರ್ಥಿಕತ್ವಂ ನೈವ ನಿಷಿಧ್ಯತೆ. ಬಾಧಸ್ಯ ಆಕಾರ ಶಾಸ್ತ್ರಿಬಾಧೆ ಪ್ರದರ್ಶಿತಃ ನೇದಂ ರಜತಂ ಭವದ್ಭಿಃ ನಿಷಿಧ್ಯತೆ ಪಾರಮಾರ್ಥಿಕತ್ವಂ. ತರ್ಹಿ ಬಾಧಬುದ್ಧಿಸ್ಯ ನಾತ್ರ ಪಾರಮಾರ್ಥಿಕತ್ವಂ ಇತಿ. ನೇದಂ ರಜತಂ ಇತಿ ರಜತಭೇದಃ ಯದಾ ಉಚ್ಯತೆ ತರ್ಹಿ ವಿಶೇಷ್ಯಾಂಶೇ ಭ್ರಮತ್ವಂ ನ ಸ್ವೀಕುರುವಂತಿ ಇತಿ ಸ್ಥಿತಿರಸ್ತಿ. ಅತಃ ಅಸ್ಮಾಭಿಃ ಕಿಂ ವಿಚಾರಣೀಯಮಸ್ತಿ ವಿಶಿಷ್ಟಂ ನಾಮ ಕಿಂ ಕುತ್ರ ತದ್ ಮಿಥ್ಯಾ ಭವತಿ ಕುತ್ರ ನ ಭವತಿ ಇತಿ ಕಿಂಚಿತ್ ವಿಚಾರಣೀಯಮಸ್ತಿ. ಇದಾನೀಂ ವೇದಾಂತಾನಾಂ ತತ್ವಾವೇದಕತ್ವಂ ವಾ ಅತತ್ವಾವೇದಕತ್ವಂ ವಾ ಇತಿ ವಿಚಾರಃ ಮೂಲೆ ಪ್ರಸ್ತಾಪಿತಃ. ದ್ವಿತೀಯಾಭಾವವತ್ ಬ್ರಹ್ಮ ಬೋಧಕತ್ವೇ ವೇದಾಂತಾನಾಂ ಅತತ್ವಾವೇದಕತ್ವಾಪತ್ತಿ ಕೃತ. ಅತತ್ವಾವೇದಕತ್ವಾಪತ್ತಿ ಕುತಃ ಭವತಿ ಭ್ರಮಜನಕತ್ವಾತ್ ಭವತಿ. ಭ್ರಮೇ ತಾವತ್ ಕಶ್ಚನ ಅಂಶಃ ಸತ್ಯಃ ಭವತಿ ಇತ್ಯೇತಾವತ ತಾರ್ಷ ಭ್ರಮಜನಕಸ್ಯ ಪ್ರಮಾಣಸ್ಯ ತತ್ವಾವೇದಕತ್ವಂ ನೈವ ವಕ್ತುಂ ಶಕ್ಯತೆ.